दशकं 50। तरलमधुकृद्वृन्दे बृन्दावनेथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरलीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगतीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमतचरणे बिभ्रद्बिभ्रामयन् मुहुरुच्चकैः कुहजनमहावृक्षे चिक्षेपितक्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण क्षोणीरुहक्षतकानने दिवि परिमिलद्वृन्दाः बृन्दारका कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धनि ऊर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तः बालैः सहेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरसोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्भगं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगलन्नग्निप्रख्यं पुनर्धृतम् उद्वमन् दलयितुमगात्रोट्या कोट्या ददाशु भवान् विभो कलजनभिदा चुञ्चुः चञ्चो प्रगृह्य ददारतं सपदि सखजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनोगणे विरति सुमनो वृन्दं बृन्दावनात् गृहमय्यथाः ललितमुरलीनादं दुरानिशम्य वधूजनैः त्वरितमुपगम्याराद आरूढमोदमुदीक्षितः जनितजननी नन्दानन्द समीरणमन्दिर प्रतितवसते शौरे दूरीकुरुष्व ममामयान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।